Hello, welcome to Achar and Dhyan Academy. In this particular video, we are going to chant some of the shloka which are essential for the deep learning of the subject Roganidhana Vikrita Vigyana, that is Ayurveda Diagnostics. So here, first of all, why we need to know about these particular shloka? When you think about it, when you are making this particular learning a habit, so this becomes the routine, and the person can able to remember anytime, anywhere, and while having an interaction with the patient or the colleagues or the friends or the Ayurveda practitioners or Ayurveda learners or the Ayurveda patients are coming to Ayurveda field, they can able to relate those informations so that they can able to practice the Ayurveda even much better way. So regarding the dosha prakopa karana, nyaya madapa tarpana prapatana dhanga kshaya jagarat vega namcha vidharana datishucha shaitya datitra satah रुक्षक्षोभकषायतिक्तकटुकैरेभिः प्रकोपं रजेत् वायुर्वारिधरागमे परिणते चान्ये अपराह्णे अपि च कट्पं लोष्णविदाहि तीक्ष्णलवणक्रोधोपवासातपस्त्रीसम्पर्कतिलातसीदधीसुराशुक्त आरनालादिभिः भुक्ते जीर्यते भोजने च शरदि ग्रीष्मे सति प्राणिनां मध्याह्ने तथा अर्धरात्रिसमये पित्तं प्रकोपं रजेत् गुरुमधुररसात्स्निग्धदुग्धैक्षुभक्षद्रवदधि दिननिद्रा अपूपसर्पिष्प्रभूरैः तुहिनपतनकाले श्लेष्मणः सम्प्रकोपः प्रभवति दिवसादौ भुक्तमात्रे वसन्ते. दोषक्षयकारण व्यायामोनशनं चिन्ता रुक्षाल्पप्रमिताशनं वातातपोभयं शोको रुक्षपानं प्रजागरः तपशोणितशुक्राणां मलानां चातिवर्तनं कालो भूतोपघातश्च ज्ञातव्याः क्षयहेतवः. दोषप्रकोपकर्म स्रंसव्यासव्यधस्वापासादरुक्तोदभेदनं सङ्गाङ्गभङ्गसङ्कोचवर्तहर्षणतर्षणं कम्पपारुष्यसौशिर्यशोषस्पन्दनवेष्टनं स्तम्भः कषायर्सा वर्णः शावोर्णोऽपि वा कर्माणि वायोः पित्तस्य दाः रागोष्मपाकिताः स्वेदः क्लेदः श्रुतिः कोदः सदनं मूर्छनं मदः कटुकाम्लवरसौवर्णः पाण्डुरारुणवर्जितः श्लेष्मणः स्नेहकाठिन्यकण्डूशीतत्वगौरवं बन्धोपलेपस्तैमित्यशोफापक्तितिनिद्रताः वर्णः श्वेतोरसौस्वादुलवणौचिरकारिताम्. दोषधातुमलवृद्धिक्षयलक्षण वृद्धस्तु कुरुते निलः कार्श्यकाष्णुष्णुकामित्वकम्पानाहशकृद्ग्रहान् बलनिद्रेन्द्रियभ्रंशप्रापभ्रमदीनताः पीतविन्मूत्रनेत्रत्वक्षुत्रदाहाल्पनिद्रताः पित्तं श्लेष्माग्निसदन प्रसेकालस्य गौरवं श्वैत्यशैत्यशथाङ्गत्वं श्वासकासातिनिद्रताः रसोऽपि श्लेष्मवत्रक्तं विसर्पप्लीहविद्रधीन् कुष्ठवाताश्रपित्ताश्रगुल्मपकुशकामलाः व्यङ्गाग्निनाशसम्मोहा रक्तत्वं नेत्रमूत्रताः मांसं गण्डार्बुदग्रन्थिगण्डोरुदरवृद्धिताः कण्ठादिष्वधि मांसं च तद्वन्मेधस्सदाश्रमम् अल्पेऽपि चेश्रुते श्वासं स्विक्स्तनोदरलम्बनम् अद्य अस्त्यद्यस्त्यदि दन्तांश मज्जा नेत्राङ्गगौरवं पर्वसु स्थूलमूलानि कुर्यात् कृच्छ्राण्यरूंषि च अतिस्त्रैकामतां वृद्धं शुक्रं शुक्राश्मरीमपि कुक्षपाद्मानमाटोपं गौरवं वेदनांशकृत् मूत्रं तुभस्ति निस्तोदं कृते अप्यकृतसंयतां स्वेदोति स्वेददौर्गन्ध्यकण्डूरेवं च लक्षयेत् लिङ्गं क्षीणे निलिङ्गस्य साधोल्पं भाषिते हितं संज्ञामोहस्तथाश्लेष्मवृद्ध्युक्तामयसम्भवः पित्ते मन्दोऽनलशीतं प्रभाहानिकफेभ्रमः श्लेष्माशयानां शून्यत्वं रुद्रवष्टतसन्दितां रसे रोक्षं श्रमः शोषो ग्लानिशब्दासहिष्णुतां रक्ते अम्लशिशिरप्रीतिशिरा शैथिल्यरुक्षताः मांसे अक्षग्लानि गण्डस्विशुष्कतासन्धिवेदनाः मेधसि स्वपनं कट्या प्लिख्नो वृद्धिः कृशाङ्गता अस्न्यसि सोदसदनं दन्तकेशनखादिषु अस्तनां मज्जनि सौशिर्यं भ्रमस्तिमिरदर्शनं शुक्रे चिरात् प्रसिच्येत शुक्रं शोणितमेव वा तोदोत्यर्थं ऋषणयोर्मेढ्रं धूमायतीव च पुरीषैवायुरन्त्राणि सशब्दो वेष्टयन्निव कुक्षौ भ्रमति यात्यूर्ध्वं हृत्पार्श्वे पीडयन् भृशं मूत्रेऽल्पं मूत्रयेत्कृच्छाद् विवर्णं सहस्रमेव वा स्वेदे रोमच्युते स्तब्धरोमता स्फुटनं त्वचः. सामन्यराम दोषलक्षण
वायु सामो बंधाग्नि साध तंद्रांतरकूजनैः वेदनाशोपनिस्तोदे क्रमशृङ्गानि पीडयन् विचरेदिकपच्चापि गृह्णाति कुपितवृषम् स्नेहाद्यैर्वृद्धिमाप्नोति सुरमेघोदये निशि निरामो विशदो रुक्षो निर्विबन्धोऽल्पवेदनः विपरीतगुणैश्शान्तिं स्निग्धैर्याति विशेषतः दुर्गन्धम् हरितं श्यामपित्तमम्लं स्थिरं गुरु अम्लिकाकण्ठहृद्दाहकरं सामं विनिर्दिशेत् आतां रिपीतमत्तिष्णं रसे कटुकमस्थिरं पक्वं विदन्ति विज्ञेयं रुचिपक्तिबलप्रदम् आविलस्तन्तुलस्यानकण्ठदेशे अवतिष्ठते सामो बलासो दुर्गन्धः क्षुद्गारविघातकृत् तेन वान्पिण्डितः पाण्डुनिस्सारो गन्ध एव च पक्वः स एव विज्ञेयश्चेदवान् वक्त्रशुद्धिकृत् दोषोपक्रम वातस्योपक्रमः स्नेहः स्वेदः संशोधनं ऋतो स्वाद्वं ललवणोष्णानि भोज्यान्यभ्यङ्गमर्दनं वेष्टनं त्रासनं सेको मद्यं पौष्टिकगौडिकं स्निग्धोष्णावस्थयोगस्ति नियमः सुखशीलता दीपनेपाशनिस्तिग्धा स्नेहाश्चानेकयोनयः विशेषान्मेद्यपिशितरसतैलानुवासनं पित्तस्य सर्पिषः पानं स्वादुशीतैर्विरेचनं स्वादितिक्तकषायाणि भोजनान्योषधानि च सुगन्धिशीतहृदयानां गन्धानामुपसेवनं कण्ठे गुणानां हाराणां मणीनां मुरसाधृतिः कर्पूरचन्दनौ क्षीरे अनुरेपक्षणे क्षणे प्रदोषश्चन्द्रमासौदं हारिगीतं हिमोनिलः अयन्त्रणसुखं मित्रं पुत्रसन्दिग्धमुग्धवाक् छन्दानुवर्तिनोदाराः प्रियाशीलविभूषिताः शीताम्बुधारा गर्भाणि गृहाण्युद्यानदीर्घिकाः श्रुतेतुपलस्वच्छसलिलाशयसैकते साम्भोजलतीरान्ते कायमाने द्रुमाकुले सौम्याभावाः पयः सर्पिर्विरेकश्च विशेषतः श्लेष्मणो विधिना युक्तं तीक्ष्णं वमनरेचनम् अन्नं रूक्षाल्पतीक्ष्णोष्णं कटुतिक्तकषायकं दीर्घकालसम्मद्यं रतिप्रीतिः प्रियाकरः अनेकरूपो व्यायामश्चिन्तारूक्षं विमर्दनं विशेषाद्वमन्यूष क्षौद्रं मेदोघ्नमौषधं धूमोपवासा दण्डोषा निःसुखत्वं सुखाय च श्रुतोमूल प्राणवहानां स्रोतसां हृदयं मूलं महास्रोतश्च उदकवहानां स्रोतसां तालुमूलं क्रोम च अन्नवहानां स्रोतसाम् आमाशयो मूलं वामं च पार्श्वं रसवहानां स्रोतसां हृदयं मूलं दश च धमन्यः रक्तवहानां स्रोतसां यकृन्मूलं प्लीहा च मांसवहानां स्रोतसां स्नायुर्मूलं त्वक् च मेदोवहानां स्रोतसां मृक्कौ मूलं वपावहनं च अस्थिवहानां स्रोतसां मेदौ मूलं जघनं च मज्जावहानां स्रोतसाम् अस्थिनिमूलं सन्धयश्च शुक्रवहानां स्रोतसां वृषणौ मूलं शेफश्च मूत्रवहानां स्रोतसां अस्थिर्मूलं वङ्क्षणौ च पुरीषवहानां स्रोतसां पक्वाशयो मूलं स्थूलबुदं च स्वेदवहानां स्रोतसां मेदो मूलं लोमकूपाश्च स्रोतदुष्टिकारण क्षयात्सन्धारणाद्रौक्षात् व्यायामाक्षुदितस्य च प्राणवाहीनि दुष्यन्ति श्रोतां शन्यैश्च दारुणैः औष्ण्यादामात्पयात्पानात् अतिशुष्कान्नसेवनात् अम्बुवाहीनि दुष्यन्ति तृष्णायाश्चातिपीडनात् अतिमात्रस्य चाकाले चाहितस्य च भोजनात् अन्नवाहीनि दुष्यन्ति वैगुण्यात् पावकस्य च गुरुशीतमतिस्निग्धमतिमात्रं समश्नतां रसवाहीनि दुष्यन्ति चिन्त्यानां चातिचिन्तनात् विदाहीन्यन्नपानानि स्निग्धोष्णानि द्रवाणि च रक्तवाहीनि दुष्यन्ति भजतां चातपानलौ अभिष्यन्तीनि भोज्यानि स्थूलानि च गुरूणि च मांसवाहीनि दुष्यन्ति भुक्त्वा च स्वपदां दिवा अव्यायामादिवा स्वप्नात् मेद्यानां चातिभक्षणात् मेदोवाहीनि दुष्यन्ति वारुण्याश्चातिसेवनात् व्यायामादतिसंक्षोभात् अस्थनामतिविघट्टनात् अस्थिवाहीनि दुष्यन्ति वातलानां च सेवनात् उत्पेशादत्यभिश्चन्दादभिघातात् प्रपीडनात् मज्जावाहीनि दुष्यन्ति वारुण्याश्चातिसेव विरुद्धानां च सेवनात् अकालयोनिगमना निग्रहादतिमैथुनात् शुक्रवाहीनि दुष्यन्ति शस्त्रक्षाराग्निभिस्तताम् मूत्रिदोदकभक्षस्त्रीसेवनात् मूत्रनिग्रहात् मूत्रवाहीनि दुष्यन्ति क्षीणस्याभिक्षतस्य च सन्धारणादत्यशनादजीर्णाध्यशनात् तथा वर्चो वाहीनि दुष्यन्ति दुर्बलाग्नेः कृशस्य च व्यायामादतिसन्तापाशीतोष्णक्रमसेवनात् स्वेदवाहीनि दुष्यन्ति क्रोधशोकभयैस्तथा श्रोतोदुष्टिलक्षण प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति तद्यथा अतिसृष्टम् अतिबद्धं क्वपितमल्पाल्पमभीष्टं वा सशब्दशूलमुच्छ्वसन्तं दृष्ट्वा प्राणवहान्यस्य श्रोतांसि प्रदुष्टानीति विद्यात् प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति तद्यथा जिह्वा ताल्वोष्टकण्ठक्लोमशोषं पिपासां चातिप्रवृद्धां दृष्ट्वा उदकवहान्यस्य श्रोतांसि प्रदुष्टानीति विद्यात् प्रदुष्टानां तु खल्वेषाम् इदं विशेषज्ञानं भवति तद्यथा
अनन्नाभिलषणम् अरोचकाविपाकौ छद्यं च दृष्ट्वा अन्नवहान्यस्य स्रोतांसि प्रदुष्टानीति विद्यात्। अश्रद्धाचारचुश्चास्य वैरस्यमरसरज्ञता ऋल्लासो गौरवं तन्द्रा साङ्गमर्दोज्वरस्तमः। पाण्डुत्वं श्रुतसाम्रौदः क्लैव्यं साधः कृशाङ्गता नाशोग्नेरयथा कालं वलयः पलितानि च। रसप्रदोषजा रोगाः वक्ष्यन्ते रक्तप्रदोषजाः। कुष्ठवीसर्पपिडगा रक्तपित्तमसृग्धरः। गुदमेढ्रास्य पाकश्च प्लीहा गुल्मूथ विग्रदिः। नीलिकाकामला व्यङ्गः पिप्लवस्त्यलकालकाः। ददृश्चर्मदलं शुत्रं पामाकोठास्रमण्डलम्। अधिमांसार्बुदं कीलं गलशालुकशुण्डिके। पूतिमांसालजिगण्डगण्डमालोपजिह्विकाः। निन्दितानि प्रमेहाणां पूर्वरूपाणि यानि च। अध्यस्थिदन्तौ दन्तास्ति भेदशूलं विवर्णतां। केशलोमनकश्मश्रु दोषाश्चास्ति प्रदोषजाः। ऋक्पर्वणां भ्रमौ मूर्छा दर्शनं तमसस्तथा। अरुषां स्थूलमूलानां पर्वजानां च दर्शनं। शुक्रस्य दोषक्लैव्यम् अहर्षणं। रोगी वा क्लीबमल्पायुर्विरूपं वा प्रजायते न चास्य जायते गर्भः पतति प्रस्रवत्यपि। शुक्रं विदुष्टं सापत्यं सदारं बाधते नरं। प्रदुष्टानां तु कल्वेषाम् इदं विशेषज्ञानं भवति तद्यथा। अतिसृष्टमतिबद्धं प्रकुपितमल्पाल्पमभीष्णं वा बहलं सशूलं मूत्रयन्तं दृष्ट्वा मूत्रवाहन्यस्य स्रोतांसि प्रदुष्टानीति विद्यात्। प्रदुष्टानां तु कल्वेषाम् इदं विशेषज्ञानं भवति तद्यथा। कृच्छ्रेणाल्पाल्पं सशब्दशूलम् अतिद्रवम् अतिग्रथितम् अतिबहु च उपशन्तं दृष्ट्वा पुरुषवाहन्यस्य स्रोतांसि प्रदुष्टानीति विद्यात्। प्रदुष्टानां तु कल्वेषाम् इदं विशेषविज्ञानं भवति तद्यथा। अस्वेदनम् अतिस्वेदनं पारुष्यम् अतिश्लक्ष्णताम् अङ्गस्य परिदाहं लोमहर्षं च दृष्ट्वा स्वेदवाहन्यस्य स्रोतांसि प्रदुष्टानीति विद्यात्। सामनिरामपुरुषलक्षणम् संसृष्टमेभिर्दोषैस्तु न्यस्तमप्सवसीदति। पुरुषं वृषदुर्गन्धि पिच्छिलं चामसंज्ञितम्। एतान्येव तु लिङ्गानि विपरीतानि यस्य वै लाघवं च विशेषेण तस्य पक्वं विनिर्दिशेत्। अग्निदृष्टिनिदान अभोजनादजीर्णाति भोजनाद्विषमाशनात्। असात्मगुरु शीताति ऋक्षसन्तुष्टभोजनात्। विरेकोमनस्नेह विभ्रमाद् व्याधिकर्षणात्। देशकारत्व विषम्याद् वेगानां च विधारणात्। दुष्यत्यग्निस दुष्टोन्नं न तत्पचति लघ्वपि। अपच्यमानं शुक्तत्वं यात्यन्नं विषरूपताम्। डियर् एन् ए मेम्बर्स्, सो दीस् आर् दि लक्षण, दीस् आर् दि श्लोक दट् वन् हेस् टु गेट् फेमिलियरैस्ड्। सो दीस् आर् दि डिटेल्स् आफ् दोस् श्लोक दट् ऐ हेव् चाण्टेड् सो फार् एण्ड् द रेफरेन्स् आर् बीङ्ग् मेन्शन्ड् हियर्. If you start these continuously, if you start these shloka continuously for a period of, depending upon your convenience, 7 days or 14 days or 21 days or 30 days and even much more, then you will be getting the proficiency in learning this particular shloka, and you can apply it even in your day-to-day scenarios or real-life scenarios. So dear ANA members, so what are the major key takeaways from today's discussion? Mention in the comment box. And what would you like to have the videos in the coming sessions, mentioned in the comment box. And if you are liking this particular video, then spread this particular video to the maximum number of true Ayurveda learners so that we can make a huge movement out of this particular small message. That's all for today. Thank you.